श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्दा गोविन्दा। दशकं 59 वेणुगानवर्णनं। त्वद्वपुर्नवकलाय कोमलं प्रेमदोहनमशेषमोहनं ब्रह्मतत्त्वपरचिन्मुदात्मकं वीक्ष्य सम्मुमुहुरन्वहं स्त्रियः। मन्मथोन्मथितमानसाक्रमात् त्वद्विलोकनरतास्ततस्ततः गोपिकास्तवनसेहिरे हरे काननोपगतिमप्यहर्मुखे निर्गते भवति दत्तदृष्टयः त्वद्गतेन मनसा मृगेक्षणाः वेणुनादमुपकर्ण्य दूरतः त्वद्विलासकथयाभिरेमिरे काननान्तम् इतवान् भवानपि स्निग्धपादपतले मनोरमे व्यत्ययाकलितपादमास्थितः प्रत्यपूरयत वेणुनालिकां मारबाणधुतखेचरीकुलं निर्विकारपशुपक्षिमण्डलं द्रावणं च दृशदाम् अपि प्रभो तावकं व्यजनि वेणुकूजितं वेणुरन्ध्रतरलाङ्गुलीदलं तालसञ्चलितपादपल्लवं तत्स्थितं तव परोक्षम् अप्यहो संविचिन्त्य मुमुहुर्व्रजाङ्गनाः निर्विशङ्खभवदङ्गदर्शिनीः खेजरिः खगमृगान् पशूनपि त्वत्पदप्रणयिकाननं च ताः धन्यधन्यम् इति नन्वमानयन् आपिबेयम् अधरामृतं कदा वेणुभुक्तरसशेषम् एकदा दूरतो बत कृतं दुराशयेति आकुला मुहुरिमाः समामुहन् प्रत्यहञ्च पुनरित्थमङ्गनाः चित्तयोनिजनितादनुग्रहात् बद्धरागविवशास्त्वयि प्रभो नित्यमापुरिह कृत्यमूढताम् रागस्तावज्जायते हि स्वभावात् मोक्षोपायो यत्नतः स्यान्न वा स्यात् तासां त्वेकं तद्वयं लब्धमासीत् भाग्यं भाग्यं पाहि मां मारुतेश। सर्वत्र गोविन्दनाम संकीर्तनं गोविन्दा गोविन्दा। श्रीहरये नमः।